गङ्गादेवीभ्यो नमः। ध्यानार्थे अक्षतं समर्पयामि। गङ्गादेवीभ्यो नमः। स्नानान्ते सर्वोपचारार्थे गन्धपुष्पाक्षतं समर्पयामि। गङ्गादेवीभ्यो प्रीयतां नमो नमः। ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि कुरु। गङ्गादेवीभ्यो नमः। अनन्तकोटि नमस्कारं समर्पयामि। नमस्कार करिएगा। ॐ अपवित्र पवित्रो वा सर्वावस्थान् गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सा वासाभ्यन्तरशुचये पुण्डरीकाक्षाभिनाथो गङ्गा विष्णु। ॐ माधवाय नमः, केशवाय नमः, नारायणाय नमः, स्वाहा। हस्तं प्रक्षालित गोविन्दाय इति नमो नमः। ॐ तिलकं ते महद्पुण्यं पवित्रं पापनाशनम् आपदाहर्ते नित्यं लक्ष्मी तिष्ठतु सर्वदा। ॐ देशभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि, जयं देहि, यशो देहि। यशो।